केन्द्रीय संस्कृत विश्वविद्यालयस्य मुक्त स्वाध्याय पीठस्य शृंगेरी स्वाध्याय केन्द्रस्य प्रस्तुतिः स्वाध्याय पाठः ध्वनिपाठः। स्रष्टुराद्या वहति विधिहुतं याः वीर्या च होत्री ये द्वे कालं विधत्तश्रुतिविषयगुणा या स्थिता व्याप्य विश्वं या माहुः सर्वबीजप्रकृतिरिते या प्राणिनः प्राणवन्तः प्रत्यक्षाभिप्रपन्नस्तनुभिरवतु हस्ताभिरष्टाभिरीशः। शकुन्तला। आत्मगतं स्वगतं हृदय मा उत्ताम्य एषा त्वया चिन्तितानि अनसूया मन्त्रयते। तस्य शकुन्तलायाः तस्याः हृदयम् अपि डोलायमानम् अस्ति, हृदयमपि कुतूहलितमस्ति, कुतूहलयुक्तमस्ति। शकुन्तला अपि सकुतूहला वर्तते। एषा आगतः एषः राजा कः स्यात् इति सापि जिज्ञासुः अस्ति। का शकुन्तला। तस्याः मनसि अपि भवान् कुतः समागतः, कस्मिन् वंशे उत्पन्नः इति प्रष्टव्यमिति अस्ति, सङ्कोचमनुभवति। इदानीं तस्याः मनसि यदस्ति तदेव अनसूया पृष्टवती राजानं प्रति। शकुन्तलायाः मनसि यदस्ति तदेव अनसूया पृष्टवती। अतः एतस्याः सा स्वयं कथयति, हे हृदय, आत्मानमेव कथयति, हे हृदय मा उत्ताम्य। उत्ताम्य इत्युक्ते उद्वेगम् उत्कण्ठां मा प्राप्नुहि, उत्कण्ठां न प्राप्नुहि। ताम्य, ताम्य इत्युक्ते तमुकाङ्क्षायाम् इति धातुः। ताम्यति इति, ताम्य इति लोट्, लोट् मध्यमपुरुषे एकवचनं, तमुकाङ्क्षायां। ताम्यति इत्युक्ते काङ्क्षति इत्यर्थः। उत्ताम्य इति उत्काङ्क्षते इत्यर्थः। उत्काङ्क्षति इत्युक्ते उत्कण्ठिता भवति। किं, कस्मिन् विषये? दुष्यन्तस्य परिचयप्राप्तिविषये। दुष्यन्तस्य परिचयं प्राप्तुम् अधिका उत्कण्ठा आसीत् खलु हृदय। इदानीं तथा अधिकाम् उत्कण्ठां न आवह। कुतः? यत् प्रष्टव्यं तत् अनसूयया पृष्टम्। इदानीं उत्तरं ज्ञातुं प्रभवति। एषा त्वया चिन्तितानि अनसूया मन्त्रयते। त्वया चिन्तितानि अनसूया, एषा अनसूया मन्त्रयते। अनसूया एव वदन्ती वर्तते, मन्त्रयते। मन्त्री गुप्तपरिभाषणे इति धातुः। मन्त्रयते, मन्त्रयेते, मन्त्रयन्ते। गुप्तपरिभाषणं, रहस्यपरिभाषणं मन्त्रयते, मन्त्रालोचनं कुर्वन्ति इति उच्यते। मन्त्री धातुः। वदति इति अत्र प्रकृते मन्त्रयते, वदति। राजा आत्मगतं। कथम् इदानीम् आत्मानं निवेदयामि? अहम् आत्मानं राजा इति वदामि उत अन्यथा वदामि इति तर्कयति, मनसि एव चिन्तयति। कथं वा आत्मापहारं करोमि? राजा इति वदामि, तत्र दोषो नास्ति। यदि अन्यथा वदामि आत्मवञ्चना भवति। तर्हि आत्मवञ्चना मा भूत् इति धिया यदि राजा इति आत्मानं परिचाययामि तर्हि अन्यथा चिन्तयेयुः, एषः राजा इति अन्तरं स्यात्। राष्ट्रस्य, भूमण्डलस्य, भारतवर्षस्य राजा अत्र सन्निहितः, एतावता अस्माभिः अन्यथा व्यवहारः कृतः, महाराजः सन्निहितः इति मत्वा गौरवमेव प्रदर्शितम् इति ताः भीताः स्युः खलु। अतः किं करोमि
राजा इति आत्मानं परिचाययामि अथवा अन्यथा परिचाय्य आत्मवञ्चनाम् अनुभवामि इति तर्कयते राजा दुष्यन्तः। भवतु एवं तावदेनां वक्ष्ये, एनाम् अनसूयाम् एवं वक्ष्ये, एवं वदामि इति विचिन्त्य प्रकाशं वदति भवति यः पौरवेण राज्ञा धर्माधिकारे नियुक्तः सोऽहम् अविघ्नक्रियोपलम्भाय धर्मारण्यम् इदम् आयातः। पौरवेण राज्ञा धर्माधिकारे नियुक्तः। पौरवः राजा, पौरवः राजा दुष्यन्तः। पौरवो नाम राजा दुष्यन्तः। तेन पौरवेण राज्ञा दुष्यन्तेन नियुक्तः अहं सोऽहम् अविघ्नक्रियोपलम्भाय निर्विघ्नतया यज्ञादि क्रिया संपादनाय धर्मारण्यम् इदम् आयातः, प्रविष्टः, समागतः। इदं धर्मारण्यम् अहमागतोऽस्मि राज्यपुरुषः सन्, नाम राज्ञा दुष्यन्तेन नियुक्तः जनः राजपुरुषः धर्मारण्यं प्रविष्टः। किमर्थम्? अत्र आश्रमपदे यज्ञादिक्रियाः निर्विघ्नाः भवन्तु, निर्विघ्नतया यज्ञादिक्रियाः सम्पादयितुं समागतोऽस्मि इत्यवोचत्। पौरवेण राज्ञा इत्युक्तवान्, स्वयमेव पौरवः, किन्तु पौरवेण नियुक्तः इति उक्तवान्, अन्यथा एव परिचायितवान्। तर्हि आत्मवञ्चना कृता, आत्मवञ्चना एव कृता, हे खलु? पौरवः इति किमर्थम् उच्यते? पौरवः इति पुरोः अपत्यं पुमान्, एषः दुष्यन्तः पुरोः अपत्यं पुमान्, अतः पौरवः। अनन्तरवर्तिनः सर्वे गोत्रापत्यानि, अन्येपि पौरवाः एव। पुरुः कः? पुरुः कः? ययातेः पुत्रः। चन्द्रवंशः कथमस्ति? अत्रि, अत्रेः पुत्रः सोमः नाम चन्द्रः, सोमस्य पुत्रः बुधः, बुधस्य पुत्रः नहुषः, बुधस्य पुत्रः पुरूरवः, पुरूरवसः पुत्रः नहुषः, नहुषस्य पुत्रः ययातिः, ययातेः द्वौ पुत्रौ पुरुः यदुः इति। पुरोः पुत्रः दुष्यन्तः, दुष्यन्तस्य भरतः, भरतस्य हस्ती इति, हस्तिनः कुरुः इति, कुरोः शन्तनुः, शन्तनुः इति, शान्तनुः इति उच्यते, शान्तनुः। शान्तनोः चित्रवीर्यः, चित्राङ्गदः, भीष्मः, विदुरः इति चत्वारः पुत्राः। तत्र शान्तनोः पत्नी सत्यवती। शान्तनोः एते पुत्राः सन्ति खलु? के पुत्राः? चित्राङ्गदः, विचित्रवीर्यः, भीष्मः, विदुरः। एतेषु चित्राङ्गदः विचित्रवीर्यः द्वावपि अपुत्रौ, तयोः सन्ततिः नास्ति। भीष्मः ब्रह्मचारी, आजन्म ब्रह्मचारी, ब्रह्मचारी व्रतम् आस्थाय तिष्ठति, अतः विदुरः अस्ति, तस्य सन्ततिः अस्ति।
पुनः विष्मा अतः शान्तनोः पत्नी सत्यवत्यां व्यासः भीष्मस्य वचनानुसारं सत्यवत्यां भगवान् व्यासः महर्षिः व्यासः नियोगपद्धत्या पुत्रं प्राप्नोति। नियोगपद्धत्या चन्द्रवंशस्य वृद्ध्यर्थं व्यासस्य सत्यवत्यां धृतराष्ट्रः पाण्डुः अत्र विदुरः पूर्वं धृतराष्ट्रः पाण्डुः विदुरः इति एवं त्रयः उत्पन्नाः। तत्र धृतराष्ट्रस्य 100 पुत्राः दुर्योधनादयः, पाण्डोः 5 पुत्राः, विदुरस्य 4 पुत्राः। दुर्योधनादयः तु मृताः भवन्ति। पाण्डोः अर्जुनः अस्ति खलु, अर्जुनस्य अभिमन्युः इति पुत्रः, अभिमन्योः पुत्रः भवति परीक्षित्, तस्य पुत्रः भवति जनमेजयः। जनमेजयपर्यन्तं चन्द्रवंशः द्वापरयुगसम्बद्धः चन्द्रवंशः इत्थमस्ति। जातं वा? तर्हि अग्रिममपि अहम् उक्तवान्। अत्र इदानीं पौरवः भवति राजा दुष्यन्तः, पुरोः पुत्रः इति कारणेन। पुरुः तु ययातेः पुत्रः, ययातेः पुत्रः पुरुः यदुः इति। पुरोः सन्ततिः पुरुवंशः अथवा पौरववंशः इति कथ्यते। यदोः सन्ततिः यदुवंशः अथवा यादववंशः, यादवाः इति उच्यते। तत्र वृष्णिः, अन्धकः, वसुदेवः, कृष्णः एवं प्रवर्तते यादववंशः। प्रकृते पौरवेण राज्ञा दुष्यन्तेन अहम् अत्र नियुक्तः अस्मि भवताम् आश्रमवासिनां योगक्षेमं अथवा यज्ञादिक्रियायाः सुखेन सम्पादनार्थम् इति। जातं वा? सुखेन सम्पादनार्थम्। अनसूया सनाथा इदानीं धर्मचारिणः, इदानीं धर्मचारिणः सनाथाः। भवतः आगमनेन धर्मचारिणः, धर्मस्य चरति इति चारी, धर्मस्य चारी धर्मचारी खलु। धर्मचारिणः इत्युक्ते धर्माचरणतत्पराः अरण्यवासिनः भवतः अत्र आगमनेन सनाथाः नाथेन अधिकारिणा युक्ताः अभूवन्, सहिताः अभूवन्। तव आगमनेन धैर्यं, यज्ञादिक्रियायाः सम्पादने धैर्यम्, अरण्यवासिनां यज्ञादिक्रियायां विघ्नाः अधिकाः भवन्ति। अत एव विश्वामित्रः रामं लक्ष्मणं च नीतवान् यज्ञस्य संरक्षणार्थमेव। तत्र बहुविधान् विघ्नान् जनयन्ति राक्षसाः यज्ञादिक्रियायाः। तत्रापि कारणमस्ति। यज्ञादिक्रियाः निर्विघ्नतया यदि सम्पद्यन्ते तर्हि हवींषि गृहीत्वा देवाः परिपोषं प्राप्नुवन्ति, पुष्टाः भवन्ति। देवाः पुष्टाः भवन्ति चेत् कदापि देवलोकस्य अधिकारः अस्माकं, तेषां भ्रातॄणाम् असुराणाम् अस्माकं न लभ्यते इति असुराः सर्वदा चिन्तयन्ति। तर्हि देवलोकस्य अधिकारप्राप्तिः भवेत् चेत् देवाः दुर्बलीकर्तव्याः।
देवाः कदा दुर्बलाः भवन्ति? यदा भूमौ यज्ञादिक्रियाद्वारा हविः भूमेः न लभ्यते। तर्हि हविः यथा न लभ्यते तथा कर्तव्यं चेत् यज्ञादिक्रियाः ध्वंसनीयाः। तर्हि राक्षसानां प्रतिदिनं कर्तव्यं किं? भूमौ यज्ञादिक्रियायाः नाशः। विश्वामित्रादि ऋषयः यज्ञक्रियायां तत्पराः भवन्ति, राक्षसाः तान् यज्ञादि कार्यविशेषान् ध्वंसयन्ति। तत् निवारयितुमेव, यज्ञं रक्षितुमेव नीतः खलु श्रीराममुनिना लक्ष्मणश्च। अतः राजा किं करोति? एतादृश यज्ञादिक्रियाः रक्षति। क्रियायाः विघ्नः यथा न भवेत् तथा यत्नं करोति। तदर्थं सनाथाः धर्मचारिणः। शकुन्तला शृङ्गारलज्जां रूपयति। शृङ्गारलज्जां रूपयति। रूपयति इत्युक्ते अभिनयति, नटति। सख्यौ उभयोः आकाशं उभयोः आकारं विदित्वा जनान्तिकम्। उभयोः आकारं विदित्वा सख्यौ पश्यतः, अरे शकुन्तला शृङ्गारभावम् आवहति, न दुष्यन्तमपि पश्यति, शकुन्तलामपि पश्यति। का अनसूया प्रियंवदा च द्वे अपि सख्यौ दुष्यन्तं शकुन्तलां च दृष्ट्वा जनान्तिकं परस्परं ते उभे एव भाषेते। हला शकुन्तले, यदि अत्र अद्य तातः सन्निहितो भवेत्, तदेव खलु, यद्यत्र तातः सन्निहितो भवेत्, परस्परं जनान्तिकं नाम राजा यथा न शृणुयात् तथा भाषते, तदा शकुन्तला ततः किं भवेत्? तातः इत्युक्ते कः? कण्वः। कण्वः यद्यत्र सन्निहितः भवेत् इति अर्धं वाक्यम् उक्तवती। यद्यत्र कण्वः सन्निहितः भवेत्, शकुन्तला कथयति, ततः किं भवेत्? सख्यौ इमं जीवितसर्वस्वेनापि अतिथिविशेषं कृतार्थं करिष्यति। इमं जीवितसर्वस्वेन, जीवितं सर्वस्वं, जीवितसर्वस्वेन भावेन, जीवितमेव सर्वस्वम् इति भावेन, सर्वात्मना इत्यर्थः। जीवितसर्वस्वेन सर्वात्मना येनम् अतिथिविशेषं पौरवं राजानं कृतार्थं करिष्यति। कृतार्थम् अकरिष्यत् नाम राजानं सः कृतार्थम् अकरिष्यत्। कः अभिप्रायः स्यात् सत्कारेण? सत्कारेण किं भो? यदि कण्वः एव अत्र अभविष्यत्, ओ तर्हि सम्यक् सत्कारं करोति स्म राज्ञः दुष्यन्तस्य इति वा? अरे जीवितसर्वस्वेनापि अतिथिविशेषं कृतार्थं करिष्यति। जीवितसर्वस्वं किम् अस्ति? कण्वस्य शकुन्तला। तैलं लिम्पन् रक्षति कण्वः महर्षिः, तथा शकुन्तलां पालयति। तर्हि जीवितसर्वस्वं नाम शकुन्तला। जीवितसर्वस्वेन इत्युक्ते शकुन्तलया कृतार्थं करिष्यति इत्युक्ते शकुन्तलां दत्वा तस्मै अनुग्रहं नाम त्वां तस्मै दत्वा तव अनुग्रहम् अकरिष्यत् इत्यभिप्रायेण व्यङ्ग्यमर्यादया उक्तवत्यौ सख्यौ। शकुन्तलापि अवगच्छति। किं वदति?
युवाम अपेतम, हट जाओ, युवाम अपेतम दूरं गच्छतां, किमपि हृदये कृत्वा मन्त्रयेते, न युवयोः वचनं श्रोष्यामि, किमपि हृदये कृत्वा मन्त्रयेते, हृदये किमपि अन्यं भावं धृत्वा भाषेते, न युवयोः वचनं श्रोष्यामि, युवयोः वचनं न शृणोमि इति। श्रोष्यामि लृट् लकार धातुः श्रुश्रवणे, श्रुश्रवणे धातु, श्रुश्रवणे, शृणोति। राजा वयमपि तावत् भवत्योः सखीगतं पृच्छामः, तावत् भवत्योः सखीगतं पृच्छामः। वयमपि इत्युक्ते अहमित्यभिप्रायेण, आत्मनि बहुवचनम्, अहमपि युवयोः सखीगतं पृच्छामि, नाम सख्याः अन्तरङ्गं पृच्छामि इत्यर्थः। अनन्तरं किमस्ति? आर्य अनुग्रहः इव इयमभ्यर्थना, इयमभ्यर्थना अनुग्रहः इव। राजा भगवान् काश्यपः शाश्वते ब्रह्मणि स्थितः इति प्रकाशः, इयञ्च वत्सखी तदात्मजा इति कथमेतत्? कथमेतत्? दुष्यन्तः अहमपि सख्याः आत्मगतं पृच्छामि इति। सखीगतं, सखीगतम् इत्युक्ते सखीं ज्ञातुमिच्छामि इत्यर्थः। सखीगतं नाम सखीं ज्ञातुमिच्छामि का इति। यतोहि दुष्यन्तः, दुष्यन्तं कथमः देशः आर्येण अलङ्कृतः इत्यादिना दुष्यन्तस्य परिचयं पृष्टवत्यः। इदानीं दुष्यन्तः अपि कथयति, युवयोः सखी परिचयं प्राप्तुमिच्छामि इति। सखीगतं पृच्छामि। अस्तु, सम्यगेव पृच्छति। तदा किमिति? तातः किमस्ति? भगवान् काश्यपः, काश्यपः नाम महर्षिः कण्वः, शाश्वते ब्रह्मणि, शाश्वते ब्रह्मचारिणा ब्रह्मणि इत्युक्ते ब्रह्मचर्ये, ब्रह्मचर्ये स्थितः इति प्रकाशः। प्रकाशः नाम प्रसिद्धिः। महर्षिः काश्यपः ब्रह्मचर्यव्रतं पालयति इति प्रसिद्धिः। तर्हि इयञ्च वः सखी तदात्मजा, तस्य कण्वस्य आत्मजा पुत्री इति कथमेतत्? सः महर्षिः नाम ब्रह्मचर्ये अस्ति, तर्हि कण्वस्य पुत्री एषा शकुन्तला इति एतत् कथं भो जातं वा इति शकुन्तलायाः परिचयं जिज्ञासो पृच्छति। अनसूया शृणोतु आर्यः, अस्ति कोऽपि कौशिकः इति गोत्रनामधेयो महाप्रभावो राजर्षिः। कौशिकः इति गोत्रनामधेयः महाप्रभावः राजर्षिः कोऽपि अस्ति। राजर्षिः तस्य नाम कौशिकः इति, महाप्रभावः, गोत्रनामधेयः। कौशिकः इति गोत्रनामधेयः महाप्रभावः राजर्षिः अस्ति। श्रूयते, हाँ हाँ आम्, सः राजर्षिः वर्तते कौशिकः इति। विश्वामित्रः, कौशिकः एव विश्वामित्रः। सः राजा आसीत् खलु, राजर्षिः यदा आसीत् तदा सः कौशिकः इति। अनन्तरं सः ब्रह्मचर्य किमस्ति,
क्षत्रियधर्मं परित्यज्य तपः चचार। दिग्बलं क्षत्रियबलं ब्रह्मतेजो बलं बलम् इति ब्रह्मतेजः अवाप्तवान्। राजर्षिः कौशिकः ब्रह्मतेजः प्राप्य महर्षिः विश्वामित्रः जातः। जातं वा? महर्षिः विश्वामित्रः जातः। तस्य विश्वामित्रस्यैव मेनकायाम् उत्पन्ना इयं शकुन्तला। शकुन्तलायाः जननवृत्तान्तम् इदानीम् अनसूया कथयन्ती वर्तते। एषा शकुन्तला तस्य राजर्षेः कौशिकस्य मेनकायाम् उत्पन्ना अस्ति इति जन्मवृत्तान्तं वदन्ती वर्तते। न तु शकुन्तला कण्वस्य महर्षेः औरसपुत्री। औरसपुत्री न। पोषिता। तम आवयोः प्रियसख्याः प्रभवम् अवगच्छ। हाँ, तं कौशिकम् आवयोः प्रियसख्याः शकुन्तलायाः पितरम् अवगच्छ। प्रभवं नाम पितरम् इत्यर्थः। पितरम् अवगच्छ। कौशिकः एव शकुन्तलायाः पिता। उज्झितायाः शरीरसंवर्धनादिभिः तातकाश्यपो अस्याः पिता। उज्झितायाः अस्याः, उज्झिता नाम त्यक्ता, परित्यक्ता, परित्यक्तायाः शकुन्तलायाः अस्याः संवर्धनादिभिः पोषणादिभिः तातकाश्यपः पिता भवति। तर्हि जन्मना पिता भवति विश्वामित्रः, पोषणेन पिता भवति तातकाश्यपः। तस्याः जननकाले एव मेनका किं करोति? येनं त्वं गृहाण, येनं शिशुं त्वं गृहाण इति अवोचत मेनका विश्वामित्रं। प्रकरणं जानन्ति खलु? विश्वामित्र कथां जानन्ति वा? विश्वामित्रः क्षात्रियं धर्मं परित्यज्य घोरं तपः आचरितुं गतः। किमर्थं भो क्षात्रियधर्मं परित्यक्तवान्? एकदा सः यदा राजा आसीत्, सः वसिष्ठस्य आश्रमं जगाम। राजा कौशिकः तत्र नन्दिनीम् अपश्यत्। तां नन्दिनीम् ऐच्छत्। यदि इयं नन्दिनी राज्ये भवति तर्हि धर्मक्रियायां प्रयोजनमस्ति इत्यमन्यत। राज्ञां यजनादि त्रीणि कर्माणि भवन्ति। यजनक्रिया, अध्ययनं, यजनं खलु। पुनः दानं। दानादिक्रियायां नन्दिनी इच्छति भवान् सर्वं ददाति नन्दिनी। तर्हि तादृशी नन्दिनी कामधेनुः आश्रमे भवति चेत् उचितं वा, राज्ये भवति चेत् उचितं वा? राज्ये भवेत् खलु। अतः तद् राज्ये भवतु इति ऐच्छत्। तत्र बहुधा तथा इष्ट्वा विश्वामित्रः वसिष्ठं प्रार्थितवान् ददातु इति। वसिष्ठः अपि सत्कर्मणि निरतः। तस्यापि आश्रमधर्मपरिपालनमस्ति। अर्थात् नन्दिनी धेनुद्वारा सः नन्दिनी सेवां कुर्वाणः आश्रमधर्मं पालयति। न ददामि इत्यवोचत्। क्रुद्धः तां नन्दिनीं पीडितवान्, वसिष्ठञ्च पीडितवान्। तदा तयोः कलहः जातः। तदा एषः प्रतिज्ञातवान् कौशिकः, अरे भवान् एवम् आत्मनः राज्ञः वचनमपि धिक्करोति चेत् तत्र कारणं किमस्ति? तव ब्रह्मतेजः कारणं। तपसः आचरणेन ब्राह्मतेजः
प्राप्तवानस्मि इति खलु अहङ्कारः। तर्हि तादृशम् अहङ्कारम् अहमपि प्राप्नुयाम् इति कृत्वा दिग्बलं क्षत्रियबलं दिग् ब्रह्मतेजः बलं तर्हि तदेव श्रेष्ठम् इति मत्वा सः तपः चरितुं जगाम। राज्यं विसृज्य राज्यं परित्यज्य पुत्राय दत्त्वा सः तपः आचरितुं गतः। तपसि मग्नः यदा भवति तदा एतस्य तपसः आचरणेन अधिकः तपसः एवं हठेन तपसः आचरणेन क्लेशोपि भविष्यति कदाचित् इति मत्वा देवाः मेनकां प्रेषयन्ति तस्य तपोभङ्गाय। मेनका आगत्य हावभावादिना तस्य एकाग्रतया तपः चरतः विश्वामित्रस्य ऐकाग्र्यम् अभञ्जयत्। का मेनका। विश्वामित्रः नेत्रे उद्घाट्य पश्यति, नृत्यति पुरतः काचित् सुन्दरी स्त्री। तर्हि तया वशीभूतः सन् तया सह सङ्गं चकार। पुनः तदा सा उक्तवती सन्ततिपर्यन्तं स्थास्यामि इति उक्तवती। तद्वचनानुसारम् अनन्तरं यदा शिशु नाम शकुन्तला उत्पन्ना तदा पुत्रं भवते ददामि, अहं पूर्वमेव अवोचं पुत्रं भवते ददामि गच्छामि इति, अहं न स्वीकरोमि इति अवोचत् एषः। तदा तत्रैव कूले नदीतीरे परित्यज्य सा तु गतवती। सा लोकान्तरस्त्री, भूलोकस्य न। विश्वामित्रः तु तपः करितुं गतः। तर्हि तदा स्नानार्थमागतः एषः काश्यपः कण्वमहर्षिः दृष्ट्वा शिशुम् आश्रमम् आनीय ततः प्रभृत्य अद्यावधि पोषितवान्। अतः तस्य संवर्धनादिभिः पिता भवति एषः काश्यपः इति परिचयं कृतवती अनसूया। पर्याप्तम्। सुकृति जनहृदि परिलसित शुभवरद भाषा संस्कृतम्। भुवन भाषा संस्कृतम्, भवन भाषा संस्कृतम्। भरत भुवि परिलसित काव्य मनोज्ञ भाषा